श्रीमद् वाल्मीकिरामायणम् अयोध्याकाण्डम् एकसप्ततितमः सर्गः। उत्तीर्णानेकनदनदिको भरतो अनेकान् जनपदान् उल्लङ्घ्य यावदयोध्यां प्राप्नोति तावताम् विलोक्य अनेका शस्तान् सहस्राणि वितर्कयन् सूतं प्रति पृच्छन्श्च विमना एव राजगृहं प्रविवेश। सप्राङ्मूको राजगृहादभिनि निर्याय वीर्यवान् ततः सुदामां द्युतिमान् सन्तीर्यावेक्ष्य तां नदीं ह्रादिनीं दूरपारां च प्रत्यकस्रोतस्तरङ्गिणीं शतध्रुमतरं श्रीमान् नदीमीक्ष्वाकुनन्दनः ऐलदाने नदीं तीर्त्वा प्राप्य चापरपर्वतान् शिलामाकुर्वतीं तीर्त्वा आग्नेयं शल्य कर्पणां सत्यसन्धः शुचिर्भूत्वा प्रेक्षमाणः शिलावहाम् आभ्यगात् स महाशैलान् वनं चैत्ररथं प्रति सरस्वतीं च गङ्गां च युग्मेन प्रतिपद्य च उत्तरान् वीरमत्स्यानां भारुण्डं प्राविशद्वनं वेगिनीं च कुलिङ्गाख्यां ह्यादिनीं पर्वतावृतां यमुनां प्राप्य सन्तीर्णो बलमाश्वासयत्तदा शीतीकृत्वा तु गात्राणि क्लान्तानाश्वास्य वाजिनः तत्र स्नात्वा च पीत्वा च प्रायादादाय चोदकं राजपुत्रो महारण्यम् अनभीक्ष्णो पसेवितम् भद्रो भद्रेण यानेन मारुतः स्वमिवात्यगात् भागीरथीं दुष्प्रतरां सोक्षुदाने महानदीम् उपायाद्रातवस्तूर्णां तूर्णं प्राग्वटे विश्रुते पुरे स गङ्गां प्राग्वटे तीर्त्वा समायात् कुटिकोष्टिकां सबलस्तां स तीर्त्वात् समागाद्धर्मवर्धनम् तोरणं दक्षिणार्धेन जनवूप्रस्थं समागमन् वरुतं च ययौ रम्यं ग्रामं दशरयात्मजः तत्र रम्ये वने वासं कृत्वा सोऽप्राङ्मुखो ययौ उद्यानमुज्जिहानायाः प्रियकायत्र पादपाः सतान् सुप्रियकान् प्राप्य शीघ्रानास्थाय वाजिनः अनुज्ञाप्यात भरतो वाहिनीं त्वरितो ययौ वासं कृत्वा सर्वतीर्थे तीर्त्वा चोत्तगरगां नदीम् अन्या नदीश्च विविधैः पार्वतीयैस्तुरङ्गमैः हस्तिपृष्टकमासाद्य कुटिका मध्यवर्तत तथा रचनरव्याघ्रो लोहित्ये च कपीवतीम् एकसाले स्थानुमतीं विनते गोमतीं नदीं कलिङ्गनगरे चापि प्राप्य सालवनं तदा भरत क्षिप्रमागच्छत् सुपरिश्रान्तवाहनः वनं च समतीत्याशु शर्वर्यामरुणोदये अयोध्यां मनुना राज्ञा निर्मितां सददर्शः तां पुरीं पुरुषव्याघ्रः सप्तारात्रोषितः प्रति पति अयोध्यां
अग्रतो दृष्ट्वा सारथिं चेदमब्रवीत् एषा नातिप्रतीता मे पुण्योद्यानाप यशस्विनी अयोध्या दृश्यते दूरात् सारते पाण्डुमृत्तिकां यज्विभिर्गुणसम्पन्नैर्ब्राह्मणैर्वेदपारगैः भूयिष्ठम् मृद्धैराकीर्णा राजर्षिवरपालिता अयोध्यायां पुरा शब्दः श्रूयते तुमुलो महान् समन्तान् नरनारीणां न तमद्य न शृणोम्यहम् उद्यानानि हि सापाह्ने क्रीडित्वोपरतैर्नरैः समन्ताद्विप्रपदावद्भिः प्रकाशन्ते ममान्यथा तान्यद्यानुरुदन्तीव परित्यक्तानि कामिभिः अरण्यभृतेव पुरी सारते प्रतिभाति मां न ह्यत्र यानैर्दृश्यन्ते न गजैर्न च वाजिभिः निर्यान्तो वाभियान्तो वा नरमुख्या यथा पुरा उद्यानानि पुरा भ्रान्ति मत्तप्रमुदितानि च जनानां रतिसंयोगेश अत्यन्तगुणवन्ति च तान्येतान् यद्यपश्यामि निरानन्दानि सर्वशः स्रस्तपनैरनुपथं विक्रोशद्भिद्विद्रुमैः नाद्यापि श्रूयते शब्दो मत्तानां मृगपक्षिणां सरक्तां मधुरां वाणीं कलं व्याहरतां बहु चन्दना गुरुसम्पृक्त धूपसम्मूर्च्छितो मलः प्रवाति पवनश्रीमान् किं नु नाद्य यथा पुरा भेरी मृदङ्गवीणानां को न सङ्घटितः पुनः किमद्य शब्दो विरतः सदा दीनगतिः पुरा अनिष्टानि च पापानि पश्यामि विविधानि च किमित्तान् यमनोज्ञानि तेन सीदति मे मनः सर्वथा कुशलं सूत दुर्लभं मम बन्धुषु ह्यसति सम्मोगे हृदयं सीदतीव मे विषण्णश्रान्तहृदयस्त्रस्त संलुलितेन्द्रियः भरत प्रविवेशाशु पुरीमिक्ष्वाकुपालितां द्वारेण वैजयन्तेन प्राविशच्छ्रान्तवाहनः द्वास्तैर्वृत्ताय विजयं पृष्टस्तैः सहितो ययो स्वतने सत्वनेकां त्वनेकागृह ग्रहहृदयो द्वास्थं प्रत्यर्च्यतं जनं सूतमश्वपते क्लान्तम् अब्रवीत्तत्र राघवः किमहं त्वरया नीतः कारणेन दिनानः अशुभाशङ्कि हृदयं शीलं च पततीव मे श्रुतात्नु यादृशाः पूर्वं नृपतीनां विनाशने आकारान् स्थानहं सर्वानिह पश्यामि सारथे सम्मार्जनविहीनानि पुरुषाण्युपलक्षये असंयतकवाटानि श्रीविहीनानि सर्वशः बलिकर्मविहीनानि धूपसम्मोदनेन च अनाशितकुटुम्बानि प्रभाहीनजनानि च अलक्ष्मीकानि पश्यामि कुटुम्बिभवनान् यहम् अपेतमाल्य शोभानि असमृष्टाजिरानि च देवागाराणि शून्यानि न भान्तिह यथा पुरा देवता च प्रविद्धाश्च
यज्ञगोष्ठास्तथैव च माल्यापनेषु राजन्ते नाद्यपन्यानि वाथता दृश्यन्ते वणिजोऽप्यद्य न यथा पूर्वमत्र वै ध्यानं संविग्रहि हृदया नष्टव्यापारयन्त्रिताः देवायतनचैत्येषु दीनाः पक्षिमृगास्तथा मलिनं चाश्रुपूर्णाक्षं दीनं ध्यानपरं कृशं सस्त्रीपुंसं च पश्यामि जनमुत्कण्ठितं पुरे इत्येवमुक्त्वा भरतः सूतं तं दीनमानसः तान्यनिष्ठान्ययोध्यायां प्रेक्ष्य राजगृहं ययो तां शून्यशृङ्काटकवेक्ष्मय रत्यां रजोरुणद्वारकवाटयन्त्रां दृष्ट्वा पुरीमिन्द्रपुरी प्रकाशां दुःखेन सम्पूर्णतरो बभूव पश्यन्मनसो प्रियाणि यान्यन्यथा नास्य पुरे बभूवुः अवाक् अवाकिशरादीनमनानहृष्टः पितुर्महात्मा प्रविवेश वेश्म इति आशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अयोध्याकाण्डे एकसप्ततितमः सर्गः।